श्री कृष्ण कवचम श्री नारद उवाच। भगवान सर्वधर्मज्ञ कवचम यत् प्रकाशितम् त्रैलक्य मंगलम नाम कृपया कथय प्रभो। श्री सनत कुमार उवाच। श्रृणु वक्ष्यामि विप्रेन्द्र कवचम परमाद्भुतम् नारायणेन कथितं कृपया ब्राह्मणे पुरा ब्राह्मणा कथितं मह्यं परं स्नेहद वदामि ते अति गुह्यतरं तत्त्वं ब्रह्म मंत्रौघ विग्रहं जद्धृत्वा पठनाद् ब्रह्म सृष्टिं वितोनुते ध्रुवं जद्धृत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयं पठनात् धरणात् शंभु संहर्ता सर्वमंत्रवित् त्रैलक्या जननी दुर्गा महिषादि महासुरन् वर तृप्तन जघानैव पठनात् धरणात् दतः एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयु। इदं कवचम् अत्यन्तगुप्तं कुत्रापि नोवदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् सठाय परशिष्याय दत्त्वा मृत्युमवाप्नुवत्। त्रैलक्यमङ्गलस्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो नारायण स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु नमो नारायणाय च। भालं मे नेत्रजुगलमष्टार्ण भुक्तिमुक्तिदाः। क्लीं पायाच्छत्रजुग्मं चैकाक्षराः सर्वमोहनाः। क्लीं कृष्णाय सदा घ्राणं गोविन्दायेति जीविकं। गोपीजनपदवल्लभाय स्वाहाननं मम। अष्टादशाक्षरो मन्त्राः कण्ठं पातु दशाक्षराः। गोपीजनपदवल्लभाय स्वाहा भुजद्वयम्। क्लीं ग्लौं क्लीं श्यामलाङ्गाय नमः स्कन्धौ रक्षाक्षराः। क्लीं कृष्णाः क्लीं करौ पायात् क्लीं कृष्णायं गतो वतु हृदयं भुवनेशानः। क्लीं कृष्णाः क्लीं स्तनौ मम गोपालयग्निजायातं कुक्षिजुग्मं सदा भवतु। क्लीं कृष्णाय सदा पातु पार्श्वजुग्ममनुत्तमः। कृष्ण गोविन्दकौ पातु स्मराद्धौ जयुतौ मनुः। अष्टाक्षरः पातु नाभिं कृष्णेति द्व्यक्षरो भवतु। पृष्ठं क्लीं कृष्णकङ्गल्ल क्लीं कृष्णाय दिनान्तकः। शक्तिनि सततं पातु श्रीं ह्रीं क्लीं कृष्णठद्वयम्। उरु सप्ताक्षरं पायात् त्रयोदशाक्षरो भवतु। श्रीं ह्रीं क्लीं पदतो गोपीजनवल्लभ पदं ततः। श्रिया स्वाहेति पायु वै क्लीं ह्रीं श्रीं सदसार्णकः। जननी च सदा पातु क्लीं ह्रीं श्रीं च दशाक्षराः। त्रयोदशाक्षरः पातु जङ्घे चक्रद्दुदायुधः। अष्टादशाक्षरो ह्रीं श्रीं पूर्वको विंशदर्णकः। सर्वाङ्गं मे सदा पातु द्वारकानायको बलि। नमो भगवते पश्चद् वसुदेवाय तत्परम्। ताराद्यो द्वादशार्णोऽयं प्रत्यङ्गमां सर्वदा भवतु। श्रीं ह्रीं क्लीं च दशार्णस्तु क्लीं ह्रीं श्रीं सुरसार्णकः। गदाद्दुदायुधो विष्णुर्मम् अग्निर्दिशि रक्षतु। ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदा भवतु। तारो नमो भगवते रुक्मिणीवल्लभाय च। स्वाहेति सुरसर्णोऽयं नैऋत्यां दिशि रक्षतु। क्लीं हृषीकेशवंशाय नमो मां वरुणो भवतु। अष्टादशार्णः नमन्तो
वायव्ये मां सदावतु श्री माया काम तृष्णाय गोविंदाय दिको मनुः द्वादशार्णात्मको विष्णुरुत्तरे मां सदावतु भगभवं काम कृष्णाय ह्रीं गोविंदाय तत्परम श्रीं गोपीजनवल्लभाय स्वाहा हस्तौ ततः परम द्वाविंशत्यक्षरो मंत्रो मामैशान्ये सदावतु कालयस्य फणा मध्ये दिव्यं नृत्यं करोति तं नमामि देवकी पुत्रं नृत्यराजानम् अच्युतं द्वात्रिंशदक्षरो मंत्र अप्याधो मं सर्वदावतु कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो नंगाः प्रचोदयादेशा मं पातु च ऊर्ध्वतः इति ते कथितं विप्र ब्रह्म मंत्रौघ विग्रहं त्रैलक्य मंगलं नाम कवचं ब्रह्म रूपकं ब्रह्मणा कथितं पूर्वं नारायण मुखस्थुतं तव स्नेहनमयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुं प्रणम्य विधिवत् कवचं प्रापठेत् ततः सकृद् विस्तीर्यथा ज्ञानं स हि सर्वतपोमयः मन्त्रेषु सकलेष्वेव देशिको नत्र संशयः शतम् अष्टोत्तरं चस्य पुरश्चर्याविधिः स्मृतः हवनादिन्दसंशेन कृत्वा तत्सधयेद् ध्रुवं यदि सत्सिद्धकवचो विष्णुरेव भवेत् स्वयं मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्याभिधानतः स्पर्धा मूर्ध्व सततं लक्ष्मीर्वाणी वसेत्ततः पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् दशवर्षसहस्राणि पूजायाः फलमाप्नुवत् भुर्जे विलिख्य गूलिकं स्वर्णस्थं धारयदि यदि कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयाः अश्वमेधसहस्राणि वाजपेयशतानि च महादानानि जन्येव प्रादक्षिण्यं भुवस्तथा कलङ्नर्हन्ति तन्नेव सकृदुच्चारणात्ततः कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः त्रैलक्यं शोभयत्येव त्रैलक्यविजयी शाहि ईदं कवचमगत्वा जजद्याः पुरुषोत्तमं शतलक्ष प्रजप्तोऽपि न मन्त्रस्तस्य सिद्ध्यति इति त्रैलक्यमङ्गलं नाम श्रीकृष्णकवचं समाप्तम्।